अथ स्वस्ति वाचनं। हरिः ॐ मा आनो भद्रा क्रतवो जन्तु विश्वतो दवदासो अपरीतास उद्भिदा देवानो जथा सदमिद्वृधे असन्नपरा युवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जुयतां देवानां गुङ्रातिरविनो निवर्ततां मा देवानां सख्यमुपासेदिमा वयं देवान् आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भागं मित्रमदितिं दक्षमश्रीदम् अर्यमणं वरुणगुं सोममश्विना सरस्वतीना सुभगामयस्करत तन्नो वातो मयो भुवातुभे खजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणोतं दिक्ष्ण्याजुवम् तमीशानं जगतस्तस्थुकस्पतिं धियं जिन्वमवसेहुमहे वयम् ऊखानो यथा वेदसाम सद्वृधे रक्षिता वायुरदवदः स्वस्ताये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदश्वा मरुतः पृश्निमातरः सुवञ्जावानो विदथे कुजगमया।